ದೇವಿ ಅಪರಾಧ ಕ್ಷಮಾಪಣಾ ಸ್ತೋತ್ರವನ್ನು ಹೇಳ್ಕೊಡ್ತಾ ಇದ್ದೀನಿ ನ ಮಂತ್ರ ಯಂತ್ರಮ್ ಧ್ಯಾಂ ತದಿ ಸ್ತಿ ಕಥ न जाने मुद्रास्ते तदपि च न जाने विलपनम् परं जाने मात त्वदनुसरणं क्लेशहरणम् विधेरज्ञानेन द्रविणविरहेणालसतया विधेयाशक्यत्वात् तव चरणयोर्याच्युतिरभूत् तदेतत्क्षन्तव्यं जननि सकलोद्धारिणि शिवे कुपुत्रो जायेत क्वचिदपि कुमाता न भवति पृथिव्यां पुत्रास्ते जननि बहवः सन्ति सरलाः परं तेषां मध्ये विरलतरलोहं तव सुतः मदीयोऽयं त्यागः समुचितमिदं नो तव शिवे कुपुत्रो जाये क्वचिदपि कुमाता न भवति जगन्मातर्मातः तव चरणसेवानरचिता न वा दत्तं देवि द्रविणमपि भूयस्तव मया तथापि त्वं स्नेहं मयि निरुपमं यत् प्रकुरुषे कुपुत्रो जायेत क्वचिदपि कुमाता न भवति परित्यक्तादेव विविधविधसेवा कुलतया मया पञ्चाशीतेरधिकमपनीते तु वयसि इदानीं चेन्मातः तव यदि कृपानापि भविता निरालम्बोलम्बोदरजननिकं यामि शरणम् श्वपाको जल्पाको भवति मधुपाको पमगिरा निरातङ्क विहरति चिरं कोटिकनकैः तवापर्णे कर्णे विशतिमनुवर्णे फलमिदम् जनः को, को जानीते जननि जपनीयं जपविधौ चिताभस्मालेपो गरलमशनं दिक् पटधरो जटाधारी कण्ठे भुजगपतिहारी पशुपतिः कपाली भूतेशो भजति जगदीशैकपदवी भवानी त्वत्पाणि ग्रहणपरिपाटे फलमिदम् न मोक्षस्याकाङ्क्षा भवविभववाञ्चापि जनमे न विज्ञानापेक्षा शशिमुखी सुखे चापि न पुनः अतस्त्वां संयाचे जननि जननं यातु मम वै शिव शिव भवानीति जपतः नाराधितासि विधिना विविधोपचारैः किं रोक्षचिन्तनपरैर्न कृतं वचोभिः श्यामे धे कृपामुचितमम्बपरं तवैव आपत्सु मग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेशी नैतच्छटत्वं मम भावयेथाः क्षुधार्तशार्ता जननीं स्मरन्ति जगदम्बविचित्रमत्र विचित्रमत्रकिं परिपूर्णा करुणास्ति चेन्मयि अपराधपरम्परापरम् न हि माता समुपेक्षते सुतम् पातके नास्ति ी तत्समानहि एवं ज्ञात्वा महादेवी यथा योग्यं तथा कुरु यत्रैव यत्रैव मनोमदीयं तत्रैव तत्रैव तव यत्रैव यत्रैव शिरो तत्रैव तत्रैव पदद्वयं ते